चक्राचरसं तनूनां यत्र वितरो भवन्ति मानो मध्यानि ऋषिदा युद्धन्तौ अदितिद्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदिति पञ्चजना अदितिर्जातमदितिर्जनित्वं सर्वे देवाः प्रियन्ताः सर्वे ऋषयः प्रियन्ताः सर्वे पितरः प्रियन्ताः सर्वे ग्रहाः प्रियन्ताः सर्वाः देव्याः प्रियन्ताः सर्वाः ऋषिपत्न्याः प्रियन्ताः सर्वे वेदाः प्रियन्ताः पुण्याहमस्तु शिवमस्तु आयुष्यमस्तु आरोग्यमस्तु अविघ्नमस्तु अचलमैश्वर्यमस्तु यत्पापं तत्प्रतिहतमस्तु यश्रेयस्तदस्तु शिवं कर्मास्तु शिवं पक्षोऽस्तु शिवाऋतवः सन्तु शिवाणि नक्षत्राणि भवन्तु सर्वकर्म समृद्धिरस्तु सर्वधनधान्य सम्पूर्णमस्तु यत्पुण्यं नक्षत्रं तद्भक्कुर्वीतोपद्विषं यदा वै सूर्य उदेति अथ नक्षत्रं नैति यावति तत्र सूर्यो गच्छेत् यत्र जगन्नं पश्येत् तावत् कुर्वीत यत्कारी स्यात् पुण्याः एव कुरुते ओम भूः अद्य मया पूर्वोक्त एवं गुणविशेषणविशिष्टायाम् अस्यां सुमतिधौ अस्य देवयोः देव्याः श्रीवरलक्ष्मी देव्यै नमः परिपूर्ण अनुग्रह प्रसाद परिसिद्ध्यर्थं पूर्व संकल्पित सर्वेषां यजमानानां क्षेमस्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्याभिवृद्ध्यर्थं यजमानस्य स्वगृहे अष्टलक्ष्मी देवता स्त्रीनिवास सिद्ध्यर्थं श्री वरलक्ष्मी देव्यै नमः परिपूर्ण अनुग्रह प्रसाद फलसिद्ध्यर्थं वरलक्ष्मी देव्यै नमः व्रतकल्प पूजाख्ये कर्मणि तदंगत्वेन पुण्याः भगवज्जनकर्मणि ओम पुण्याहं भवन्तो भ्रुवन्तु ओम पुण्याहं भवन्तो भ्रुवन्तु ओम पुण्याहं भवन्तो भ्रुवन्तु ओम पुण्याहं स्वस्ति न इन्द्रो वृद्धस्तवा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षरिष्टनेमि स्वस्ति न बृहस्पतिर्दधातु पूर्वोक्तेवं गुणविशेषणविशिष्टायामस्यां स्मरितु पूर्वोक्त यजमानानां पूर्वोक्त संकल्पसिद्ध्यर्थं पुण्याहं स्वस्तिर्भवन्तो भ्रुवन्तु कर्मणे स्वस्ति पुण्याहं स्वस्तिर्भवन्तो कर्मणे स्वस्ति पुण्याहं स्वस्तिर्भवन्तो कर्मणे स्वस्ति अर्ध्यास्महव्ये नमसो वसख्या मित्रं देवं मित्रधेजन्नो अस्तु अनोराधान् हविषा वर्धयन्तः जीवेम सरदस्स वीराः त्रीणि वै देवानां वृद्धानि छन्दागुं चित्रेण सवनानि त्रयमिमे लोकाः अध्यामेव तद्वीर्य एष लोकेषु प्रतिष्ठति ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यु ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ॐ आपोज्योतिरसोऽमृतं ब्रह्मभूर्भुवस्सौरं पूर्वोक्तैवं गुणविशेषणविशिष्टायामस्यां स्फुटितौ यजमानस्य गोत्रोद्भवस्य धनञ्जय गोत्रोद्भवस्य वेङ्कटराजनामधेयस्य सुरीतानाम्याः सपुत्रकस्य शशाङ्कदत्तनामधेयस्य यजमानस्य मातृः सुब्रह्मनाम्याः सहकुटुम्बानां सपुत्रकस्य सपुत्रिकस्य सभ्रातृकस्य सबान्धवस्य सपुरोहितस्य क्षेमस्थैर्य वीर्य विजयाभयायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विधपुरुषार्थफलसिद्ध्यर्थं धनकनकवस्तुवाहन समृद्ध्यर्थं पुत्रपौत्राभिवृद्ध्यर्थं सकलव्यापाराभिवृद्ध्यर्थं श्री वरलक्ष्मी देवता अनुग्रहकटाक्षफलसिद्ध्यर्थं श्री वरलक्ष्मी देवता व्रताख्ये कर्म करिष्यमाणाः पुण्याहं वृद्धिर्भवन्तो भ्रुवन्तु ओम रुध्यतां पुण्याहं वृद्धिर्भवन्तो भ्रुवन्तु पुण्याहं वृद्धिर्भवन्तो भ्रुवन्तु रुध्यतां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोहिष्टामयो भवस्तान ऊर्जे दधातना हेरणाय चक्षसे शिवतमोरसस्तस्य भाजयते हनः सुधीर्वमातरः अस्मा अरङ्गमामवो यस्य क्षयाय जिन्मथा भोजनयथाचनः हिरण्यवर्णास्तयः पावकायासु जातः कश्यपो याश्विन्द्रः या गर्भं ददिरे विरूपास्तान आपश्चित्तस्यो नाभवन्तु या साकं राजा वरुणो याति मध्ये सत्यानृते अववस्यञ्जनानाम् सुतयो या पावकास्तान आपश्चित्तस्यो नाभवन्तु या सान् देवादिविकृण्वन्ति भक्षं या अन्तरिक्षे बहुधा भवन्ति या पृथिवी पयशोन्धन्ति शुक्रास्तान आपश्चित्तस्यो नाभवन्तु या सान् देवादिविकृण्वन्ति भक्षं या अन्तरिक्षे बहुधा भवन्ति आपश्चिद्गस्यो नाभवन्तु शिवेन मा चक्षुषा पश्यता पश्यवया तनवो वस्पृशतत्परिं हे
सर्वगागुम् अग्निगुम् रथोषदा हुवे भवमयवत्रोपनमोजोनहन्ता निरदस्संप्रयतीरः वनदराहते तस्मादानुज्यो नामस्तदावो नामानि सिन्धवः यत्रितावरुदेनतासीभगुम् समवल्घना तथायोः यतेस्तस्मादावोऽनुस्तना अपदामुक्तस्कन्दमानावेवर्तवोहिकुम् इन्द्रावस्यक्तिषद्देवे तस्माद्वान्नामवोहिकुम् देवादेवाप्यविष्टश्चन्दमाना यथावसम् उदाहृषमहेरते तस्माद्गतमुच्यते आवो भद्राकृतमिदापासुरग्ने सोमो बिभ्रत्तापयुक्ताः तीव्रोरसामरुपुजामरङ्गमामा प्राणेन सहवत्कसागन् आदित्वस्यामृतमाश्रुणाम्यामाघोषो गच्छति वाङ्घ्नासाम् मन्ये वेदानो अमृतस्य दर्हि हिरण्यवर्णा ध्रुवम् यदावः आवोहिष्टामयो भवस्तानबूर्जे तदातना महेरणाय चक्षसे योगस्य मदमोरशस्तस्य भातियते हनः उशतेरिव मातरः स्मरङ्गमामवो यस्य क्षयाय जिन्वदा आपो जनयथा जनः विस्त्रयस्वान्तरिक्षे कस्व पृथिव्या सम्भव ब्रह्मवच्च समसि ब्रह्मवच्च सायत्वा शुभगुं शुभं स्वाङ्कृतोष विश्वविश्वेभ्यस्तेन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्यः स्वस्ति दक्षिणाकालः घृतात् परिमण्ड इवाप्सु स्नेहः सर्वाधिकः सर्वसत्येषु सर्वः